ఓం నమ శివాయ శంభో శంకర. మహాశివరాత్రికి అయ్యవారికి అమ్మవారికి మంగళ స్నానం ఎల్లారు పాతి. ఓం నమ శివాయ. स्वस्तिर्मानुषेभ्यः ऊर्ध्वं दिवादवेशनं षण्णास्तद्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः। ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपाद शभोमिं विश्वतोरुत्वा आत्यरिष्टदशाङ्गुलं पुरुषैवेदं सर्वं यद्भेदं यच्च भव्यम् उदामृतत्वशेषाणः यदन्नेणाधिरोहति ओमाप्यायस्व समेतते विश्वदस्वमवृष्टिं श्रीपार्वती परमेश्वरदेवताभ्यो नमो नमः इति क्षीरेण स्नापयामि। ॐ दधिक्रावरुण अकारष्णं विष्णारस्वस्य भाजिनः शुरभिनामकाग्रत्रायकं क्षीरारिषत् श्रीपार्वती परमेश्वरस्वामी देवताभ्यो नमो नमः इति अत्र स्नापयामि। ओमाप्यायस्व समेतते विश्वदस्वमवृष्टिं भवाभाजस्य रङ्गते श्रीपार्वती परमेश्वरस्वामी देवताभ्यो नमो नमः इति क्षीरेण स्नापयामि। ओम मदक्षायन्ति सिन्धवः ओमाप्यायस्व समेतते विश्वदस्वमवृष्टिं भवाभाजस्य रङ्गते श्रीपार्वती परमेश्वरस्वामी देवताभ्यो नमो नमः इति क्षीरेण स्नापयामि। ओम मधुभाताभृतायते मधुक्षरयन्ति सिन्धवः माद्भिर्मत्योषधि मधुहस्ता मुदोषसि मधुमत्पार्थिवगुं रजस मधुभ्योरस्तनक्षुराः श्रीपार्वती परमेश्वरस्वामी देवताभ्यो नमो नमः इति मधुना स्नापयामि। ॐ दधिक्रावरणकारिष्णं विष्णारश्वभाजिनः शुरभिनामकाग्रत्रायं श्रीपार्वती परमेश्वरस्वामी देवताभ्यो नमो नमः इति मधुना स्नापयामि। ॐ शुक्रमती ज्योतिरति तेजोधिदेवो सविदात्मना सचित्रेण वित्रेण सूर्यस्य रश्मिभिः श्रीपार्वती परमेश्वरस्वामी देवताभ्यो नमो नमः इति आद्येन स्नापयामि। ॐ मधुवातावृतायते स्वादुभवस्वदिव्याय जन्मने स्वादिन्द्राय हवेति नाम्ने स्वादर्मित्राय वरुणाय वाये बृहस्पति मधुमागम् अदाभ्यः इति श्रीपार्वती परमेश्वरस्वामी देवताभ्यो नमो नमः इति चक्रेण स्नापयामि। ॐ मधुभाता ॐ स्वादुभवस्वदिव्याय जन्मने स्वादिन्द्राय हवेति नाम्ने स्वादर्मित्राय वरुणाय वायवे मधुहाताभृतायते मधुक्षरयन्ति सिन्धवः माद्भिर्मत्योषधि मधुनक्ता मुदोषसि मधुमत्पार्थिवगुं रजस मधुभ्योरस्तनपिताः मधुमान्नादाभ्यः ॐ श्रीपार्वती परमेश्वरस्वामी देवताभ्यो नमो नमः इति मधुना स्नापयामि। ॐ स्वादुभवस्वदिव्याय जन्मने स्वादिन्द्राय हवेति नाम्ने स्वादुमित्राय वरुणाय बृहस्पति मधुमागम् अदाभ्यः श्रीपार्वती परमेश्वरी देवताभ्यो नमो नमः इति मधुना स्नापयामि। ॐ नमो भगवते रुद्राय ॐ नं नमस्ते रुद्रवन्यभवतोत इषभे नमः नमस्ते अस्तु तन्वने बाहुभ्यामुतते नमः यात शिष्यमाशवं बभूवधूतनुः शिवासरध्यायातपतयानो रुद्रमय ध्याते रुद्रस्वातनोराघोरापापकादिनि तयानस्तनवासन्तमया गिरिशन्ताविजातधीः यामीशं गिरिशन्त अस्ते बिभरजस्तरे
शिवां गिद्धतां परमायुगं श्रीपुरुषं जगत् शिवेन वतधात्वा गिरिधाक्षावधामसि यथा नः परमिद्यदक्षिणं समनासत अभ्यभोचादिवक्ता प्रथमो दैव्यभजग हायिगुच्छा सर्वादम्बयं सर्वाददान्यः अतो यस्थाम्रो अनदपुष्यमङ्गलः ये चेमागं रुद्रविदो भिक्षो सिदागास्त्रजो वैशाखम् एमहे असभ्यद्रपनेरघ्रेवाविरोहिणः उदयनं गोपादृशन्नदृशन्धार्यः उदयनं विश्वापरुष्टमनुयातिनः नमो अस्तु नीलग्रीवायसहस्राक्षाय मीडुषे अदो ये अस्ति दन्तानां तेभ्यगं नमः क्रमुं च तन्वनस्तमवयोरात्तियोज्यां याश्च विश्वतपराता भगवता अवदस्य दुर्गं सहस्राक्षसुदेशे विजयशल्यावासिवनः सुमनाभव विच्छन्दनः कपर्दिनसुल्यभानवाग्निमुद अनेसन्नस्ये शिव आभरस्य सङ्गतिः या देहे नमस्ते भगवदेधनः तया अस्मान् विश्वतस्मैक्मयः परिभुजा ॐ आवो इष्टामयो भवहस्तानवोचेर्वादन नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय शरणेश्वराय शिवाय श्रीमन्महादेवाय नमः हर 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 नमः सद्भवेजामयोगवेज మంగళ స్నానంగా స్వామివారికి పాలు అందరూ కూడా పాలు పెరుగు తేనె చక్కెర మొత్తం కూడా పంచామృతాలు కలిపి ఉన్నాయి. అందరూ కూడా ఈ అభిషేకంలో పాల్గొని స్వామివారికి అభిషేకం చేసి వెళ్ళవలసిందిగా కోరుతున్నాను. ఒక్కొక్కరు వచ్చి స్వామివారికి అభిషేకం చేసి వెళ్ళండి. యాభై మంది భక్తులు కూడా ఆ పార్వతీ పరమేశ్వర స్వామి వారికి పంచామృత అభిషేకం జరుగుతుంది కావున ప్రతి భక్తులు వచ్చి ఆ కార్యక్రమంలో పాల్గొనే స్వామివారికి పంచామృత అభిషేకం చేయవలసిందిగా కోరుకుంటున్నాము. ఓం శ్రీ గురుభ్యో నమః హరి ఓం ఓం ధాతవేదధే సోనవామసో మమరాధియతో నిలహాదివేదః సన పరధరి దుర్గాని విశ్వా నావేన దిష్టంబరిదారిగ్నిః కామగ్నివర్ణాం తపసా జ్వలంతే వైరోచనీం కర్మఫలేషు దుష్టాం దుర్గాం దేవీం శరణమహం ప్రపద్యే సుతరతి తరతే నమః ఆజ్ఞే త్వం పారయానవ్యో అస్మాన్ స్వస్తి విరతి దుర్గాని విశ్వా देव अद्भुतः प्रज्ञाशतमेभ्यः सोमनाच होदारभ्यसरति स्वां चाग्नेतरवं विप्रेरस्माभ्यं च भौभाग्यमायुजिष्वा गोपिर्विष्टो मय्यन्द्राविष्णानुसर्वेण नागस्वाष्टमस्सानो वैष्णवीं लोकेशमादयन्ताम् आज्ञायणाय रुक्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात्। ॐ शान्ति शान्ति शान्ति। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो प्रभोगिनी श्रियं देवी
सुवर्णां तामिह वक्वये श्रियं चन्द्रां प्रभसां यशसां ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेणस्य त्वां ऋणे आदित्यवर्णे तपसो विजातो वनस्पतिस्तव वृक्षोरबिल्वः तस्य फलानि तव तारदन्तमायान्तरायास्य बाह्यरश्मीः उभयतु मां धीवदककीर्तिश्च मणिनाथः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मि कीर्तिनृत्यं ददातु मे क्षिप्तिभासां मरां ज्येष्ठां लक्ष्मीं नासमाम्यहम् अबोधिमनसमृद्धिं च धरवानिन्न मे गृहात् गन्धद्वारां विरादर्शां नित्यपुष्टां गरीषणीम् ईश्वरीं सर्वभूतानां दामिह वक्तये श्रीं श्रीर्मे भजतु लक्ष्मीर्मे మా దగ్గర ఉంది मनसत्कामभातस्य वधीमहे तथानागं रोमन्यस्यामहि श्रीत्रीतां यदः कर्दमेन प्रजातोतामयि शम्भवकर्दम श्रियं वासय मे कुले मातरं కాదు ఇందాక నువ్వు తడిచిపోయి అక్కడ నిన్ను కేకేస్తుంటే నువ్వు అడవుల్లో నాకు నేను ఇట్లాంటప్పుడే జాగ్రత్త ఎక్కువ పల్లపాల్లో ఉండగా తెలియట్లే పోయి నేను ఆవుపాలు పోసాను तामावह जातवेव लक्ष्मीन्मनवगामिनी यस्यां प्रमोदं गावराज्ञान्दोरमोषाणः यस्सुजीः प्रयतो वोन्वादिहीयाधार्जमन्नः श्रियप्रदस्सं च श्रीकामसततं जपेत आनन्दकर्दमत्तीरायत्मेति विसुरक्षिताः हृदयस्ते पुत्रासेन्द्रियरेव देवताः पद्मासने पद्मवोरो पद्माक्षी पद्मसंभवे ब्रह्मावदस्व पद्माक्षी येन सत्यं भवाम्यः अस्पदायी च घोदायी धनदायी महाधने धनं येषुदां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधन्धान्यं मत्स्यस्यावादिघोरजं प्रजानां भवति माता आयुष्मन्तं करोतु मां चन्द्रावां लक्ष्मीमीशानां सूर्यावां ध्रियमेश्वरीं चन्द्रसूर्याग्निधरवां श्रीमहालक्ष्मी उपास्महे धनमभ्यर्धनं वायुर्धनं शौर्योधनं वचः धनमिन्द्र बृहस्पतिर्धनं धनमस्तुते वैनतेया स्वामभवतां विवृत्रः स्वामुन्नस्य स्वामिनामह्यं ददादगामिनि नत्रदमाश्चर्यं नरभुवनाशवमतिः भवन्ति वृत्तपुण्यानां भक्तानां शीशोक्तं जलेशद परशिं च दीभावलिजो अद्वितः सर्वबीजान्यावर्मद्विषोमुखे पद्मप्रिये पद्मिपद्महस्ते पद्मालये पद्मवराहराक्षि विस्कम्भये विष्णुमनानुकूले दत्तादवद्ब्रह्मयशन्निधस्मा भासा पद्मासनस्ता विपुलकटितटिपद्मपत्राञ्जदाक्षि गम्भीरावर्तना विस्तरवरदपुरस्तोत्तमेया लक्ष्मी दिव्ये गजेन्द्रमणिगणिस्थापिताहिमकुम्भैः विघ्नन्धा पद्मास्तामसुतुलेधर्ममाङ्गल्ययुक्ताः लक्ष्मीं क्षीरसमुद्ररातनयां श्रीरङ्गारामेश्वरीं भावीभूतसमस्तदेवनितां योगैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षरलब्धुर्ब्रह्मेन्द्रगङ्गाधरां स्वां त्रैलोक्यगणक्रेन्दहजामन्येतकुन्दप्रिया शुद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीवरलक्ष्मीश्चा मम सर्वदा वराङ्कशोपासमवेदमुद्राङ्करेर्हन्त्यङ्कमादहस्तां भालार्कोटिविदतान्द्रे त्र्यम्बकेहमम्बां जगदीश्वरीतां सर्वमङ्गलमाङ्गल्ये श्री सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते सप्तमृतता हन्त यत्र धीरामनसा भागमत्रता अत्राजक्यार्यादेवतेजां लक्ष्मीरदाधिराजे प्रणाधिं वेदस्वते भादेवरवाजनेवति धीनामवित्रेवत् भौरीनुमाय जलीराणे दक्षक्षेकपदे जुपदेशाजुनिष्पदि अष्टापदे नवदे बभूवहि रास्राक्षरपरमे ध्योमन्न ओं हृद्रं च मयानेदं देवी कल्याणदायिनी भौभाग्यवर्धने
చందనం చంద్రహాన హరివల్లభే శ్రీ పార్వతీ పరమేశ్వర స్వామి దేవతాభ్యో నమో నమః హరిద్రాసనం సమర్పయామి ఓం హరిద్రంజమయానేదం దేవీ కళ్యాణదాయిని సౌభాగ్యవర్ధనం చంద్రహాన హరివల్లభే శ్రీ పార్వతీ పరమేశ్వర స్వామి దేవతాభ్యో నమో నమః హరిద్రాసనం సమర్పయామి ఓం దక్షం ఓం యయమా విశ్వాభువనాని జత్వా దృగిర్హోతాని జగాధారితానః సా ఆశిషా ద్రవిణమిష్యమానః పరమచ్చదో వర ఆవివేశ విశ్వకర్మా మనసాయ విహాయ ధాతా విధాతా పరమోత సంద్రగు ఏషామిష్టాని శమిషామదంతి యత్ర వంచరషేంతరహేతమాదః యోనప్పితా జనితాయ విధాతా యోనస్య తో అభ్యాగజ్జగన यो देवानां नामधायिक एव तगुं सम्प्रक्ष्यं भवनायन्धन्या सा आयज्यं तत्र विनगुं समास्मारुचयपूर्वे गरितारो नभून असूर्तारयसो विमानि ये भूतानि समक्रमन्देवानि नरं विदादय इजं जजानान्यादिष्माकमन्तरं भवादि नीहारेण प्रावृता भूत्याचा सूत्रवाक्यथा सच्चरन्ति परोधिमा परहेणा पृथिव्या परो देवेवेदरे गृहायत योग्यं सिद्ध्यर्थं पदमं दद्ध आत्मो यत्र देवा समगच्छन्त विश्वे तमेद्गर्भं पदमं दद्र आत्मो यत्र देवा समगच्छन्त विश्वे आदिस्यनाभावद्ये समर्थकं यस्मिन्निदं विश्वं भवनपरिस्कृतं विश्वकर्मा ह्यजक्षदेव आदिध्यन्तर्भवद्तृतीयः तृतीयः पिता जनितो शरीनपाङ्गर्भं विदधा पुरुत्र चक्षुः पितामहसा हिवीरजनेने कृतं नमाने यदेदन्त अतद्रह्मन्तपोर्वादित्यावापृथिवी अप्रवेद विश्वतशिश्वतमुखस्वतस्तावदिष्पाद सम्माहुड्यां नमति सम्प्रत्यध्यावापृथिवीजनं देवयेकः किद्गुन्दिदाधिष्ठानमारम्भं करिवृत्तिमासीदरुं जनयन् विश्वकर्मन्वदेव शिक्षादहिभ्योऽसभावस्य उद्दिशानः मुह्यं तन्ये अभिदस्वत्महास्माकं मगवा सूर्यरस्तो विश्वकर्मैश्वरस्वामि देवताभ्यो नमो नमः इति हरिद्रासोपनं समर्पयामि మంత్రపట్టు మనం చెప్పేసి అష్టోత్తర పూజ అయిపోయింది కాబట్టి మనసుగా వచ్చేసి ఓం ధనపతయే నమః ఓం ఊర్ధ్వాయ నమః ఓం హిరణ్యాయ నమః ఓం దివ్యాయ నమః ఓం భవాయ నమః ఓం సర్వ